ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यभूतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां ते नमः। या तैषु शिवतमा शिवं बभूवधेदनोः शिवा सर्व्याया तव तया न रुद्रमृडया। या ते रुद्रशिवा तनोर्घोरा पापकाशिने तया नस्तन्वाशं तमया गिरिशं ताभिषाकशेः। यामिषं गिरिशं तहस्ते बिभर्षस्तवे शिवां गिरित्रदां कुर्माहिगुं श्रीपुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छावधामसे। यथा नः सर्वं जगदक्ष्मगुं समनासत अद्य वोचति वक्ता प्रथमो दैव्याभिषेक। अहेगुं च सर्वा आञ्जम्बयन् सर्वा आशया दधान्यः असव्यस्ताम्ब्रो अर्णवत बभ्रुस्मङ्गलः। ये क्षेमागुं रुद्राभितो दिक्षो श्रिता सहस्रशो वैशागुं हेड इमहे। असव्यवसर्पति नीलग्रीवो विलोहितः उदयनं गोपादृशन्न दृशन्नुदहार्यः। उदयनं विश्वा भूतानि सदृशो मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडसे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्चधन्वनस्त्वं याशदेहस्तैशवः पराता भगवोपा अवतत्य धनस्त्वगुं सहस्राक्षिष्यते शुदे। निशीरशल्यानामुखा शिवो न सुमना भवा विज्यं धनकपर्दिनो विशल्यो बाणवागमुता अनेशन्न शेषव आभरस्य निशं गतेः। या ते हेतिर्मीदृष्टमहस्ते बभूवते धनुः शिवा सर्व्याया तव तया नो रुद्रमृडया। या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशं तमया गिरिशं तां शाकशीः। यामिषं गिरिशं तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहिगुं श्रीपुरुषं जगतः शिवेन वचसा त्वा गिरिशाच्छावधामसि। यदा नः सर्वं जगदक्ष्मगुं समना असत् अद्य वोचति वक्ता प्रथमो दैव्याभिषेक। अहेगुं च सर्वा आञ्जम्बयन् सर्वा आशया दधान्यः असव्यस्ताम्ब्रो अरुणवत बभ्रुस्मङ्गलः। ये क्षेमागुं रुद्राभितो दिक्षो श्रिता सहस्रशो वैशागुं हेड इमहे। असव्यवसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्न दृशन्नुदहार्यः। उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडसे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्चधन्वनस्त्वमुभयोरात्मयोर्जां याचिते हस्तैशवः पराता भगवोपा अवतत्य धनस्त्वगुं सहस्राक्षिष्यते शुदे। निशीरशल्यानामुखा शिवो न सुमना भवा विज्यं धनकपर्दिनो विशल्यो बाणवागुमुता अनेशन्न शेषव आभरस्य निशं गतेः। या ते हेतिर्मीदृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतत्स्वमक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायाना तथाय धृष्णवे। उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् ऋणक्त विश्वतः। अतो याशिदिस्तवार्यस्मिन्निधेयितं शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमो हिरण्यबाहवेशे नान्यदिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तस्मिन् विषीमते पतीनां पतये नमो नमो बब्लिष्याय विव्याधिनेनानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भविष्य हेत्य जगतां पतये नमो नमो रुद्राय तथा विणे क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिज्याय कक्षाणां पतये नमो नमो भवन्ते वारिवस्कृताय औषधीनां पतये नमो नमो उच्चर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुवाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिणे शिधिमते तस्कराणां पतये नमो नमो वञ्चिते परिवञ्चिते स्थायुनां पतये नमो नमो निचेर्वे परिशरायारण्यानां पतये नमो नमः श्रीकाविभ्यो जिगागुंसद्भ्यो मिष्टदां पतये नमो नमो विष्णीषणे गिरिचराय कुलञ्चानां पतये नमो नमः इषुमद्भुधन्वाविभ्यः शिवो नमो नमः तन्वानेभ्यः प्रतिददानेभ्यः शिवो नमो नमः यच्छद्भ्यो विसृजद्भ्यः शिवो नमो नमः षद्भ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः समाभ्यः सभापतिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमः आव्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमो गुणाभिस्तृग्महतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यक्षलकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षेत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो। नमः सक्षिभ्योऽर्धकारेभ्यः शिवो नमो नमः कुलालेभ्यः कर्मारेभ्यः शिवो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यः शिवो नमो नमः ईशकृद्भ्यो धन्वकृद्भ्यः शिवो नमो नमः मृगेभ्यः शिवनेभ्यः शिवो नमो नमः शिवेभ्यः शिवदेभ्यः शिवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिवविष्टाय च नमो मीडिष्टमाय च यशमते च नमो आरस्वाय च वामनाय च नमो बृहते च वर्षेशे च नमो वृद्धाय च समृद्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्राय च शिभ्याय च नमो ऊर्व्याय च वसुन्याय च नमः स्रोतस्याय च द्वितीयाय च नमो अज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो अर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रिवाय च प्रतिश्रिवाय च नमः आसुषेणाय च श्रथाय च नमः शूराय च भिन्दते च नमो वर्मिणे च वरुतिने च नमो बिल्मिने च कौचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रमृशाय च नमो दूताय च प्रहिताय च नमो निषिङ्गिणे च श्रीमते च नमः तीक्ष्णेश्वे च इदिने च नमः स्वायुधाय च सतन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सौध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः इद्रियाय च तप्याय च नमः वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्पाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवधाय च धूरेवधाय च नमो हन्त्रे च हनेशे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च तारकाय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कुल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च लाध्याय च नमः शष्पाय च फेन्याय च नमः शिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः किगुंशिलाय च क्षेणाय च नमः कपर्दिने च पुलस्तये च नमः गोष्ठाय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गक्वरेष्ठाय च नमो हृदयाय च निवेशपाय च नमः पागुं सव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लप्याय च नमो ऊर्म्याय च सौर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमः पग्रमाणाय च विघ्नते च नमः क्यदते च प्रख्यदते च नमः वक्किर्केभ्यो देवानागुं हृदयेभ्यो नमः विक्षीणकेभ्यो नमः विचिन्वत्केभ्यो नमः अनिहृदेभ्यो नमः अमिवत्केभ्यः द्रापे अन्धसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनामाभिर्मारोमो येषां किञ्चनाममुत या ते रुद्रशिवा तनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजी तया नो मृडशिवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रवरामहे मतिं यथा निशिमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातरं मृडानो रुद्रोतनो मयस्कृत क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराजय पिता तदश्यामतौ रुद्रप्रणीतो मानव महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानववदे पितरं मोतमातरं प्रियामानस्तन्वः रुद्ररीरिषः मानस्तोकेतनये मान आयुषमानो घोषमानो अश्वेशुरीरिषः वीरान् मानो रुद्रभामितो वदेर्हविष्मन्तो नमसा विधेमते आरात्ते गोप्नौत पुरुषग्ने क्षेद्वीराय सं नमस्मे ते अस्तो रक्षा च नो दिशदेव ब्रूह्यदाचनः शर्मच्छद्विबर्हा स्तुहि श्रुतं कर्तसदमिवानं मृगन्न भीममुपहत्मुग्रं मृडाचरित्रे रुद्रस्वानोऽन्यन्ते अस्मिन्योपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तपरित्वशिशुधर्मदीर्घायोः अवस्थिरामगवद्भस्तनिष्ममीढ्वस्तोकायतनयाय मृडया मीढुष्टमश्वतमशिवो न समना भव परमे वृक्षायुधं निधाय कृत्तिं वसाना चर्पिनाकं बिभ्रदागैः विकिरितविलोहितनमस्य हस्तभगवः यास्ते सहस्रगुं हेतयो न्यमस्मिनोपन्तताः सहस्राणि सहस्रदा बाहोस्तव हेतयः तासामीशानो भगवः प्राचीनामुखाकृते सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसे नमो रुद्रेभ्योऽस्मिन् महत्तर्णवे अन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्ठाः सर्वादक्षमाचराः। नीलग्रीवाश्रीकण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासकपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदां प्रदक्ष्य इलप्रदाय विदः ये तीर्थानि प्रचरन्ति श्रीकावन्तो निषङ्गिणः य एतावन्तश्च भूयागं सश दिशो रुद्राविदस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषावन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोर्दीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं विस्मच्नो द्वेषितं भोजं वेददामि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षमामृतात्। यो रुद्रो अग्नो यो अप्सयोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। एते सहस्रमहितं पाशा मृत्योर्मर्त्याय हन्तवे। చెప్పండి ಹೇಳ್ರಿ. ತಾನ್ ಯಜ್ಞಸ್ಯ ಮಾಯಯ ಸರ್ವ ನವ ಯಜಾಮಹೇ ಮೃತ್ಯವೇ ಸ್ವಾಹ ಮೃತ್ಯವೇ ಸ್ವಾಹ. ಓಂ ನಮೋ ಭಗವತೆ ರುದ್ರಾಯ ವಿಷ್ಣವೇ ಮೃತ್ಯುರ್ಮೇ ಪಾಹಿ ಸದಾ ಶಿವೋಂ. ಅಪ ಮೃತ್ಯುರ್ ನಶ್ಯತು ಆಯುರ್ ವರ್ಧತಾಂ. ಓಂ శాంతి శాంతి శాంతి. నీళ్ళు అయిపోతే మళ్ళీ నీళ్ళు పోయండి, అట్లా అట్లే పట్టుకోండి. ఓం అగ్నా విష్ణు సజోస సేమా వర్ధంత వాంగిరः ద్యుమ్నైర్వాజేభిరాగతం వాజశ్చ మే ప్రసవశ్చ మే ప్రయతిశ్చ మే ప్రసిద్ధిశ్చ మే धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे प्राणश्च मे पानः च मे व्यानश्च मे सुश्च मे चित्तञ्च मे आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मा ओजश्च मे सहश्च माश्च मे जरा च मा आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे परोगुंश्च मे शरीराणि च मे ज्येष्ठञ्च माधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राव्या च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे त्विषश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे स्यञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे शिरञ्च मे लयश्च मा ऋतञ्च मे अमृतञ्च मे क्ष्मञ्च मे नामश्च मे जीवातुश्च मे दीर्घायित्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे ऊर्च मे सुहृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्धश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रञ्च मौद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुचा मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कोयवाच मे नञ्च मे क्षुश्च मे व्रीहयश्च मे वा आश्च मे माशा आश्च मे तिला आश्च मे मुद्घाच मे कल्वा आच मे गोधूमा आच मे प्रियंगवत्समेण वच्च मे श्यामका आच मे निवारा आच मे अश्माच मे मृत्तिकाच मे गिरयश्च मे पर्वताच मे शिखदाच मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मा आपश्च मे वीरुदश्च मोषधश्च मे कृष्णपश्चञ्च मे कृष्णपश्चञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे ऋतश्च मे मश्च मितिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे स्विनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च उपागुंसुश्च मे अन्तर्यामश्च मे इन्द्रवायवश्च मे मैत्रावरुणश्च मा आस्मिनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च मा। आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रहाश्च मेति ग्राह्या आश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्निवतश्च मे हार्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सृचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मा उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतवृक्षमादवनीयश्च माग्नेत्रञ्च मे हविर्धानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशा आश्च मे पशताश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरीरङ्गलयो दिशश्च मे यज्ञेन कल्पन्तां ऋक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे व्रतञ्च मे अहोरात्रयो आवृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेतां गर्भा आच मे वत्सा च मे त्रिविश्च मे त्रिवीच मे दित्यवाच मे दित्यौही च मे पञ्चाविश्च मे पञ्चावीच मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्यौही च मे षष्ठवाच मे षष्ठौही च मे उक्षा च मे वशा च मे ऋषभस्या मे वेहच्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पन्तां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतागुं चक्षुर्यज्ञेन कल्पतागुं श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुर्दश मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च विजयश्च कृतश्च स्वश्च मूर्धा च विष्णुश्यान्त्यायनिश्यान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुरज्ञनिर्बृहस्पतिर्तामधाने शगुंशिषद्विश्वे देवासो ओक्तवाच पृथ्वी मातर्मा मा हिगुंषे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमध्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तो शोभायै पितरो न वदन्तो। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्येनातिरोहति एतावानस्य महिमा अतो जायागुंश्च पुरुषः पादो अस्य विश्वा भूतानि त्रिपादश्यामृतं दिवे त्रिपादोर्ध्वदयित्पुरुषः पादो अशेहा भवात्मनः ततो विश्वं विक्रामत शासनानशनि अभि तस्माद्विराड जायत विराजो अधिपुरुषः स जातोऽत्यरिच्यता पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्याशीदाज्यं ग्रीष्म इद्भस्य रद्धवे सप्ताश्यासन् परिदयः त्रिसप्तसमिधकृताः देवा यद्यज्ञं तन्वानाः अबद्धं पुरुषं पशुं तं यज्ञं बर्हिषे प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्यार्षयश्चये तस्माद्यज्ञात् सर्वहुतः रुचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माज्जाता अजावयः यत्पुरुषं विददुः कदिदा व्यकल्पयन् मुखं किमस्य कौ बाहु कावरूपादावच्छेते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य द्वैष्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽद्यौः समवर्ततां पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्तादिमदा जहार शक्र प्रविद्वान् प्रतिशस्यतस्रः त्वमेवं विद्वान् अमृत इह भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते। तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः। यो देवेभ्यो आतपदे यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः। नमो ऋषाय ब्राह्मणे ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे। ह्रीश्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनो व्यात्तम् इष्टं मनीषाण अमुं मनीषाण सर्वं मनीषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे। ॐ शान्ति शान्ति शान्तिः।